अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वदरुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। अस्तु, इदानीं अस्माभिः कारिकात्रयम्, इदानीं कारिका 24तः अस्माभिः स्वीकरणीयमस्ति। विषयः चलति स्म स्फोटानां प्रभेदः इति। स्फोटस्य प्रभेदः इति विषयः। स्फोटप्रभेदे तत्र जातिस्फोटः इति अनन्तरं व्यक्तिस्फोटः इति प्रकारद्वयं तत्र उक्तम्। तदाधारेण 93तमकारिकायां तत्र जातिस्फोटविषये तत्र प्रतिपादितं न, तत्र प्रथमं किमस्ति, जातिस्फोटवादिनां मतं तत्र उपपादितं 93 मध्ये। अनेकव्यक्त्यभिव्यङ्ग्या जातिस्फोट इति स्मृताः कश्चित् व्यक्तय एवास्य ध्वनित्वेन प्रकल्पिता इति। तर्हि तदनन्तरं पुनः तद् उक्तम्, अनेकव्यक्त्यभिव्यङ्ग्या जातिस्फोट इति स्फोटः द्विविधः, जातिस्फोटः व्यक्तिस्फोटः च। व्यक्तिस्फोटे तु वर्णपदवाक्यव्यक्तिस्फोटकाः भवन्ति, तत्रापि जातिस्फोटेपि एवमेवं भवन्ति इति तदुक्तं। ध्वनित्वेन प्रकल्पिताः इति तत्र उक्तम्। तदस्तु, तद् वयं प्रतिपादितवन्तः। तदनन्तरं पुनः इदानीं सिद्धान्तिमतम् उपस्थापयति तत्र कारिका 94, अर्थात् घटपदरूपेण व्यञ्जकध्वनिना यदा घट इति वयम् उच्चारणं कुर्मः, तत्र कश्चित् ध्वनिः भवति, सः व्यञ्जकध्वनिः भवति। तेन व्यञ्जकध्वनिना घटजातिः न, तत्र एकं नित्यं शब्दतत्त्वम् अवबुध्यते इति अस्ति। अर्थात् तत्र वस्तुतः ये कीदृशस्य शब्दतत्त्वस्य बोधनं भवति इति तत्र व्यञ्जकध्वनिना एकस्य नित्यस्य शब्दतत्त्वस्य तत्र बोधनं भवति इति सिद्धान्तिमतम् अनया कारिकया उपस्थाप्यते आचार्येण। वयं कारिकां पठामः, तदनन्तरम् अग्रे विवरणं करिष्यामि। अविकारस्य शब्दस्य निमित्तैर्विकृतो ध्वनिः उपलब्धौ निमित्तत्वम् उपयाति प्रकाशवत्। पुनरेकवारम्, अविकारस्य शब्दस्य निमित्तैर्विकृतो ध्वनिः उपलब्धौ निमित्तत्वम् उपयाति प्रकाशवत्। अस्तु, तत्र एवमस्ति, अविकारस्य शब्दस्य निमित्तैः विकृतः ध्वनिः उपलब्धौ निमित्तत्वम् उपयाति प्रकाशवत् इति अस्ति। अविकारस्य शब्दस्य निमित्तैः विकृतः ध्वनिः उपलब्धौ निमित्तत्वम् उपयाति प्रकाशवत् इति पदच्छेदः। प्रकाशवत् इति अस्ति। प्रकाशवत् यदा दीपस्य प्रकाशः इव, प्रकाशवत्। घटपटादीनां प्रकाशवत् इति अस्माभिः तत्र योजनीयम्। घटपटादीनां
प्रकाशवत् इति योजनीयं। तत्र घटपटादीनाम् इति अस्माभिः अध्याहारः करणीयः। तर्हि घटपटादीनां प्रकाशवत् इत्युक्ते वस्तुतः कथमस्ति इत्युक्ते दीपस्य प्रकाशः, तत्र दीपस्य प्रकाशः वस्तुतः प्रकाशे घटपटादयः न अन्तर्भूताः। प्रकाशे घटपटादयः नास्ति, प्रकाशात् भिन्नमस्ति तत्। तर्हि प्रकाशे अवर्तमानाः घटपटादिज्ञानम् अस्ति खलु। तत्र प्रकाशे तु एतत् न भवति, प्रकाशेन सह कोऽपि सम्बन्धः नास्ति घटपटादीनां, तत्तु भिन्नमेव अस्ति। परन्तु किं भवति, घटपटादीनां ज्ञानस्य कारणं भवति प्रकाशः, घटपटादीनां ज्ञानस्य कारणं भवति। एवमेवं तर्हि प्रकाशे घटपटादि अस्ति वा? नास्ति। प्रकाशे घटपटादयः न सन्ति, घटपटादयः भिन्नः, परन्तु प्रकाशः घटपटादीनां ज्ञानस्य कारणं भवति, प्रकाशयति इत्यर्थः। एवमेव ध्वनौ अपि किमस्ति, नित्य वस्तुतः आन्तरिकः शब्दः, ध्वनेः प्रकाशः तत्र कारणं भवति। ध्वनिः किं भवति, कारणं भवति। कस्य कारणं भवति? शब्दस्य प्रकाशने कारणं भवति। प्राकृतध्वनिः किं भवति, तस्य प्रकाशने, कस्य प्रकाशने? शब्दस्य प्रकाशने कारणं भवति। यथा घटपटादीनां प्रकाशने दीपस्य प्रकाशः कारणं भवति, वस्तुतः दीपस्य प्रकाशः घटपटादीषु न वर्तते, भिन्नं, तेन सह सम्बन्धः नास्ति। एवमेव अत्रापि कथमस्ति, तत्र स्पष्टं वदति आचार्यः, कथं भवति, अत्र आन्तरिकस्य शब्दस्य प्रकाशने ध्वनिः कारणं भवति इति उक्तं। तत्र एवं वदति, अर्थात् कण्ठ ताल्वादिस्थानेषु वायोः अभिघातेन ध्वनिपरिपाकः भवति। कण्ठ ताल्वादिस्थानेषु वायोः अभिघातः भवति, अभिघातेन किं भवति, अभिघातेन तत्र किं भवति, ध्वनेः परिपाकः भवति। ध्वनि करेक्ट् ध्वनिः बहिरायाति, परिपाकः भूत्वा तत्र किं भवति, तत्र ध्वनेः विकारः इत्युक्ते ध्वनेः उत्पत्तिः अस्ति। यदा प्रकाशेन, दीपस्य प्रकाशेन यदा घटः प्रकाशमानः भवति, तत् पश्यतु, दीपः आनीतः, तथा घटः दृष्टः। किं दीपस्य आगमनात् पूर्वं, घट प्रकाशस्य आगमनात् पूर्वं घटः नासीत् इति नास्ति, घटः तत्रैव आसीत्, परन्तु किं जातं, दीपस्य प्रकाशे घटः प्रकाशितः, दीपस्य प्रकाशेन घटः प्रकाशितः। एवमेवं शब्दः पूर्वमेव आसीत्, तत् केवलं ध्वनिना सह शब्दः अभिव्यक्तः, ध्वनिना सह शब्दः अभिव्यक्तः, ध्वनिना सह शब्दः अन्यस्य कृते अभिव्यक्तः। शब्दः तु यदा यदा अहं किं वदामि तत् सर्वं मम अन्तः तु अस्ति एव, तत् केवलं ध्वनिना किं भवति, तस्य प्रकाशनं भवति, भवन्तः अवगन्तुं शक्नुवन्ति, अन्यथा अवगन्तुं न शक्नोति। तर्हि मम कथनात् पूर्वमपि एते आशयाः मम मनसि सन्ति एव, यदि मम मनसि नास्ति तर्हि अहं कथं वदामि। यदा अत्र कश्चन वस्तुविशेषः अस्ति, कश्चन वस्तुविशेषः अत्र अस्ति, तद् यदा दीपः प्रकाशते तद् दृश्यते। यदि दीपस्य प्रकाशनात् पूर्वमपि सः वस्तुविशेषः अत्र आसीदेव, दीपस्य प्रकाशेन केवलं सः अभिव्यक्तः इति अस्ति। तद्वद् ध्वनेः विकारेण शब्दः प्रकाशितः भवति। शब्दस्य प्रकाशनात् पूर्वमपि शब्दः आसीत्, तत्र संशयः नास्ति, शब्दः पूर्वमपि आसीत्। तत्र वस्तुतः आन्तरिकम् अप्रकाशितं शब्दतत्त्वम्, आन्तरिकम् अप्रकाशितं शब्दतत्त्वं विकृतध्वनिना अभिव्यक्तं भवति इत्यर्थः। इति सामान्यतः कारिकायाः आशयः। इदानीं वयम् अन्वयक्रमेण पश्यामः। यथा घटपटादीनां प्रकाशवत्
वायोः निमित्तैः निमित्तैः इति अस्ति। निमित्तैः इत्युक्ते वायोः निमित्तैः, वायोः इति तत्र प्राणवायुः उच्चारणार्थं भवति। तस्य निमित्तैः इत्युक्ते अभिघातरूपेण इत्यर्थः। निमित्तं नाम वायोः निमित्तं नाम अभिघातः। तत्र अभिघातरूपेण किं भवति? विकृतध्वनिः, तत्र निमित्तैः विकृतध्वनिः किं भवति? अविकारस्य शब्दस्य उपलब्धौ निमित्तत्वम् उपयाति। यथा प्रकाशः, प्रकाशवत् इत्युक्ते प्रकाशः इव निमित्तैः, वायोः निमित्तैः भिन्न भिन्न अभिघातेन विकृतध्वनिः, विकृतध्वनिः नाम तत्र विकृतध्वनिः अर्थात् तत्र विकृतशब्दस्य भिन्नः अर्थः, अत्र विकृतः शब्दस्य वैकृतध्वनिः इत्यर्थः नास्ति, परिपक्वः ध्वनिः इत्यर्थः, ध्वनिपरिपाक इति अर्थः। तत्र पक्वः ध्वनिः, निमित्तैः पक्वः ध्वनिः, निमित्तैः इति वायोः अभिघातः, तेन पक्वः ध्वनिः, विकृतः ध्वनिः। विकृतः ध्वनिः नाम विशेषेण कृतः ध्वनिः, अभिघातेन विशेषकृतध्वनिः भवति, केवलं तथा नास्ति, कोऽपि वा शब्दः न, तत्र विशेषकृतध्वनिः भवति। सः ध्वनिः किं भवति? निमित्तत्वम् उपयाति, निमित्तं भवति। उपयाति इत्युक्ते, उपयाति इत्युक्ते तत्र किं भवति? कारणं भवति इत्यर्थः। निमित्तत्वम् उपयाति, निमित्तत्वं प्राप्नोति इत्यर्थः। कस्मिन् विषये निमित्तं भवति? उपलब्धौ, प्राप्तौ, अवगमने। कस्य अवगमने? शब्दस्य अवगमने निमित्तत्वम् उपयाति। शब्दस्य अवगमने, शब्दस्य उपलब्धौ, शब्दस्य प्राप्तौ, शब्दस्य अभिव्यक्तौ निमित्तत्वम् उपयाति। कीदृशस्य शब्दस्य? अविकारस्य शब्दस्य इत्यर्थः। अविकारस्य शब्दस्य, अविकारस्य शब्दस्य इत्युक्ते आन्तरिकस्य स्वच्छन्दस्य शब्दस्य इत्यर्थः। आन्तरिकस्य स्वच्छन्दस्य, अविकारस्य, विकाररहितस्य, नित्यस्य, आन्तरस्य शब्दस्य इत्यर्थः। अर्थात् अविकार शब्दस्य कः अर्थः? विकाररहितस्य, नित्यस्य, आन्तरस्य शब्दस्य इत्यर्थः। आन्तरस्य शब्दस्य किं भवति? निमित्तत्वम् उपयाति, निमित्तत्वम् उपयाति अर्थात् तत्र तस्य अवगमने कारणं भवति, बोधने कारणं भवति। किं कारणं भवति? ध्वनिः कारणं भवति। कथं कारणं भवति? प्रकाशवत्। यथा प्रकाशः पूर्वं नासीत् तथापि वस्तुः आसीत्, प्रकाशः यदा जातः वस्तु अभिव्यक्तः। एवमेवं शब्दः पूर्वम् आसीत्, ध्वनिना सह शब्दः अभिव्यक्तः, ध्वनिः प्रकाशः भवति। कस्य प्रकाशः भवति? शब्दस्य प्रकाशकः भवति ध्वनिः इत्यर्थः। तेन कारणेन तत्र वस्तुतः किमस्ति? व्यञ्जकध्वनिना घटजातिः न भवति, तत्र बोधितः भवति वस्तुतः एकस्य नित्यस्य शब्दतत्त्वस्य तत्र बोधः भवति एकैकध्वनेः उच्चारणेन इति तस्य कथनस्य आशयः। पश्यतु पुनरेकवारं तत्र वयम् अन्वयं पश्यामः। तत्र कथमस्ति? घटपटादीनां प्रकाशवत्। स्पष्टं तत्र एकं दृष्टान्तमुक्तं दर्शितम्, एकदृष्टान्तं पूर्वं दर्शितवान् आचार्यः। प्रकाशः दीपस्य प्रकाशः, प्रकाशवत् इत्युक्ते दीपस्य प्रकाशः इत्यर्थः स्वीकरणीयः। दीपस्य प्रकाशवत् इत्यर्थः। घटपटादीनां प्रकाशवत् निमित्तैः। कस्य निमित्तैः? वायोः निमित्तैः इत्युक्ते वायु, प्राणवायु, प्राणवायोः अभिघातेन विकृतः ध्वनिः, परिपक्वः ध्वनिः। विकृतः ध्वनिः इत्युक्ते पक्वः, परिपक्वः ध्वनिः अविकारस्य शब्दस्य, अविकारस्य शब्दस्य इत्युक्ते आन्तरस्य विकाररहितस्य नित्यस्य शब्दस्य उपलब्धौ, उपलब्धौ प्राप्तौ अभिव्यक्तौ
निमित्तत्वम् उपयाति, कारणं भवति, निमित्तत्वं प्राप्नोति इत्यर्थः। इति तस्य कारिकायाः सामान्यतः कारिकायाः आशयः एवमस्ति। तत्र एवमस्ति, पुनरपि एकवारं, घटपटादीनां प्रकाशवत् वायोः निमित्तैः विकृतः ध्वनिः अविकारस्य शब्दस्य उपलब्धौ निमित्तत्वम् उपयाति इति कारिकायाः अर्थः। एतावत् स्पष्टमस्ति। तर्हि वयम् एतां कारिकाम् एकवारं पठामः, तदनन्तरम् अग्रिमविषयं प्रति गच्छामः। अविकारस्य शब्दस्य अविकारस्य शब्दस्य निमित्तैर्विकृतो ध्वनिः विकृतो ध्वनिः उपलब्धौ निमित्तत्वम् उपयाति प्रकाशवत्। इदानीम् अस्माकम् अग्रिमः विषयः तत्र एवमस्ति, 95तः आरभ्य तत्र 91 पर्यन्तं तत्र विषयः अस्ति। अहं पूर्वम् उक्तवान् अस्मि एतत् सर्वं, तथापि तत्र 95तः एकाधिकशत पर्यन्तं तत्र विषयः अस्ति। किं? स्फोटे ध्वनिकृतः कालभेदः तस्य प्रतीति इति विषयः। 95तः एकाधिक-100 पर्यन्तं ध्वनिकालः स्फोटे ध्वनिकालः ध्वनिकृतकालभेदस्य प्रतीति इति विषयः। तत्र भिन्नभिन्नविषयाः तत्र भवन्ति। स्फोटस्य अनन्तरं ध्वनेः व्यङ्ग्यव्यञ्जकभावः अत्र एकः विषयः। ध्वनिस्फोटयोः समानदेशत्वं, व्यञ्जकगतस्य अनित्यस्य व्यङ्ग्ये अभावः इत्यादि विषयः अत्र चर्च्यते। कारिका 95 तः अर्थात् 6-7 कारिकाः सन्ति, तत्र एते विषयाः चर्च्यन्ते। 95 तः एकाधिक-100 पर्यन्तं तत्र व्यङ्ग्यव्यञ्जकयोः योग्यता नियता अस्ति। व्यञ्जकस्य अनित्यता व्यङ्ग्ये नास्ति। तस्य उदाहरणं ध्वनिगतकालभेदस्य स्फोटकालभेदस्य च कारणम् इत्यादि विषयः तत्र चर्च्यते। एते विषयाः अत्र चर्चिताः भवन्ति। तत्र 95 इति प्रथमा कारिका तत्र अस्ति। तत्र प्रथमं कारिकां पश्यामः। तत्र 25 कारिकाम् एकवारं वयं पठामः, तदनन्तरं वयम् अग्रे गच्छामः। सरला कारिका अस्ति, अधिकविशेषः नास्ति। कारिकां पठामि, तदनन्तरं पुनः अग्रे वयं तस्य अवतारिकाम् अहम् अनन्तरं वदामि। न चानित्येष्वभिव्यक्तिर् नियमेन व्यवस्थिता आश्रयैरपि नित्यानां जातीनां व्यक्तिरिष्यते। पुनरेकवारं वयं पठामः। न चानित्येष्वभिव्यक्तिर् नियमेन व्यवस्थिता आश्रयैरपि नित्यानां जातीनां व्यक्तिरिष्यते।
जातीनां व्यक्तिरिष्यते। इष्यते। अस्तु। अत्र कश्चन विषयः आरभते। भवन्तः सर्वदा वदन्ति नित्यः शब्दः ध्वनिना अभिव्यक्तः भवति इति। शब्दः नित्यः, परन्तु कथं भवति इति ध्वनिना अभिव्यक्तः भवति इति भवन्तः वदन्ति। तर्हि अत्र कश्चन प्रश्नः, यः अभिव्यक्तः भवति सः लोके सामान्यतया अनित्यमिव दृश्यते, अनित्यः भवति। उदाहरणाय प्रकाशेन घटः अभिव्यक्तः भवति। प्रकाशेन घटः अभिव्यक्तः भवति, परन्तु तत्र कथमस्ति, सः घटः अनित्यः अस्ति। तत्र घटः अभिव्यक्तः भवति। केन अभिव्यक्तः भवति? प्रकाशेन अभिव्यक्तः भवति। सः घटः नित्यः वा अनित्यः वा? अनित्यः अस्ति। एवमेवं सः अत्र प्रतिपादयति। एवं पूर्वपक्षः एषः पूर्वपक्षः किमस्ति? यः कोऽपि वा जगति प्रपञ्चे अभिव्यक्तः भवति तस्य अनित्यत्वम् अस्ति इति पूर्वपक्षः। तस्मात् पक्वेन ध्वनिना अभिव्यक्तः शब्दः अपि अनित्यः इति आशंकां मनसि निधाय आचार्यः एतां कारिकाम् उपस्थापयति। पूर्वपक्षः स्पष्टः, अर्थात् भवताम् अवतारिका स्पष्टा। अर्थात् यः कोऽपि वा जगति अभिव्यक्तः भवति सः अनित्यः। उदाहरणं प्रकाशेन घटः अभिव्यक्तः भवति, घटः अनित्यः। तर्हि परिपक्वेन ध्वनिना यः शब्दः अभिव्यक्तः भवति सः शब्दः अपि अनित्यः इति शङ्का। तस्याः शङ्कायाः समाधानम् अस्यां कारिकायां वर्तते। पश्यामः। न च अनित्येषु अभिव्यक्तिः नियमेन व्यवस्थिता, आश्रयैः अपि नित्यानाम् जातीनां व्यक्तिरिष्यते इति उच्यते। न च अनित्येषु अभिव्यक्तिः नियमेन व्यवस्थिता, आश्रयैरपि नित्यानां जातीनां व्यक्तिरिष्यते इति तत्र पदच्छेदः। तत्र एवमस्ति अन्वयः। अन्वयप्रकारं पश्यामः। नित्यानां जातीनाम् इति। नित्यानां जातीनाम् इत्युक्ते यदा गोत्वं घटत्वम् इत्यादि नित्यानां जातीनाम् इति अर्थः। जाति नित्यमस्ति। यदा पञ्चगावः नश्यन्ति तदापि गोत्वम् इति तु तिष्ठति। घटाः शतघटाः नष्टाः भवन्ति चेदपि घटत्वम् इति जातिः तु भवत्येव। तर्हि तेन कारणेन ते नित्यानि। तत्र नित्यानां जातीनाम् इत्युक्ते गोत्वं घटत्वम् इत्यादि नित्यानां जातीनाम् आश्रयः कः? वस्तुतः घटं घटपटादिकं। तत्र आश्रयः नाम यदा गोत्वं तस्य आश्रयः गौ, यदा घटः घटत्वं तस्य आश्रयः घटः। तर्हि एवं तस्य घटपटादि व्यक्तिभिः इति अर्थः। आश्रयैः इत्युक्ते घटपटादि व्यक्तिभिः किं भवति? आश्रयैः व्यक्तिः इष्यते। आश्रयैः व्यक्तिः इष्यते। व्यक्तिः इष्यते इत्युक्ते प्रकाशनम् इच्छति। अर्थात् नित्यानां जातीनाम् आश्रयैः घटपटादि व्यक्तिभिः व्यक्तिः इष्यते। व्यक्तिः नाम अभिव्यक्तिः, प्रकाशनम् इष्यते।
इत्युक्ते तत्र विषयः एवमस्ति। अनित्याः घटपटादयः अभिव्यक्ताः भवन्ति, परन्तु अनित्याः एव अभिव्यक्ताः भवन्ति, अथवा अभिव्यक्ताः ये भवन्ति ते सर्वे अनित्याः इति नियमः नास्ति। अर्थात् कथम्? अनित्याः एव अभिव्यक्ताः भवन्ति, अभिव्यक्ताः सर्वेपि अनित्याः इति नास्ति, तथा नास्ति। किमर्थं नास्ति? अर्थात् उभयतापि व्यवस्था नास्ति, उभयतापि व्यवस्था नास्ति, उभयतापि नास्ति, उभयतापि नास्ति इत्युक्ते ये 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 नित्या अनित्याः भवन्ति ते सर्वे अभिव्यक्ताः भवन्ति इति वा, ये ये अभिव्यक्ताः भवन्ति ते सर्वे अनित्याः भवन्ति वा इति व्यवस्था तु नास्ति। उदाहरणं, यदा घटत्वम् इत्यादि जातिः नित्यमस्ति, परन्तु एषा जाति एवमेवम् अनित्यव्यक्तिभिः प्रकाशितः भवति, अभिव्यक्तः भवति। यदा घटत्वम् इति जाति कथम् अभिव्यक्तः भवति? घटत्वम् इति जातिः तु अमूर्तमस्ति, तस्य अभिव्यक्तिः नाम घटेन भवति, घटव्यक्ति भवति तत्र। घटव्यक्ति किमस्ति? घटव्यक्ति अनित्यमस्ति। घटत्वं किमस्ति? नित्यमस्ति, जाति अस्ति। घटत्वं नित्यं जाति, तद् घटत्वं नित्यं जाति घटव्यक्तिना अभिव्यक्तः भवति। तर्हि नित्यं जाति अभिव्यक्त व्यक्ति, तर्हि तत्र नित्यम् अनित्यभेदः अस्ति एव। तत्र उभयमपि नित्यम् इति वा उभयमपि अनित्यम् इति वा नास्ति। अर्थात् नित्यव्यक्ति नित्या जाति अनित्यव्यक्तिना प्रकाशितः भवति। स्पष्टं खलु? यदा घटः इति व्यक्ति तु नित्यं नास्ति, तद् भग्नं भवति, नष्टं भवति, नश्यति। परन्तु घटत्वम् इति जाति नश्यति वा? न नश्यति। घटत्वं तु नित्यमस्ति, जाति नित्यमस्ति, तस्य नाशः नास्ति। घटः नश्यति, तर्हि जाति घटत्वं नित्यम् अनित्येन घटव्यक्तिना प्रकाशितः भवति इति अस्ति। एवमेवं तत्रापि शब्दः नित्यं, तत् शब्द नित्यशब्दः किं भवति? अनित्येन ध्वनिना प्रकाशितः भवति, अभिव्यक्तः भवति। तत्र को वा दोषः? तत्र को वा दोषः? लोके तदस्ति एव, लोके तद् भवति। लोके एवं नियमः नास्ति। यद् अनित्यं भवति तदेव अभिव्यक्तं भवति, यद् नित्यं भवति तदेव तद् कदापि अभिव्यक्तं न भवति, तथा किमपि नास्ति नियमः इति आचार्यः कथयति। तदेव नित्यानां जातीनाम् आश्रयैः इत्युक्ते घटपटादि व्यक्तिभिः व्यक्तिः इष्यते। एवम् अनन्तरं वस्तुतः अभिव्यक्तं यद् भवति तद् नित्यमेव भवति। तत्र किमस्ति इत्युक्ते अभिव्यक्ति भवति इत्युक्ते किमस्ति? अभिव्यक्ति नाम किमस्ति? अभिव्यक्ति नाम उत्पत्ति नास्ति। अभिव्यक्ति नाम उत्पत्ति नास्ति। अभिव्यक्ति नाम पूर्वं तद् गोचरं नासीत्, तदनन्तरं तद् गोचरम् अभवत्, तस्य नाम अभिव्यक्ति इति। अभिव्यञ्जनम् अभिव्यक्ति इत्युक्ते पूर्वं न आसीत्, तस्य उत्पत्तिः अभवत् इति अर्थः नास्ति। अभिव्यक्तिः नाम पूर्वं तद् गोचरं नासीत्, यथा श्रवणगोचरं वा भवतु, नेत्रगोचरं वा भवतु, पुनः तस्य गोचरत्वम् अप्राप्तं, स गोचरः जातः इत्यर्थः तस्य इति विषयः। तत्र शब्दनित्यता इति पूर्वमेव अस्ति, तत्र संशयः नास्ति। शब्दः नित्यः इति पूर्वमेव अस्ति। तस्य केवलं किं भवति? तस्य केवलं तत्र केवलं तस्य अभिव्यक्तिः भवति इत्यर्थः। तेन कारणेन
आचार्यः कुत्रापि वा भवतु शब्दस्य उत्पत्तिः ध्वनिना भवति इति न वदति। उत्पत्तिपक्षः न अङ्गीकृतः अस्ति आचार्य। शब्दस्य उत्पत्ति इति प्रयोगः कुत्रापि नास्ति। शब्दस्य अभिव्यक्ति इति प्रयोगः अस्ति। अन्यथा आचार्यः वदति स्म शब्दस्य उत्पत्तिः इति। कुत्रापि शब्दस्य उत्पत्तिः इति प्रयोगः नास्ति। वयं कुत्रचित् यदा प्रातःकालस्य व्याकरणाध्ययनवर्गे वयं व्युत्पत्ति इति वदामः, तत्रापि उत्पत्ति इति नास्ति। रूपव्युत्पत्ति, रूपस्य व्युत्पादनं करोति, तत्र उत्पत्ति नास्ति। शब्दस्य कदापि उत्पत्ति न भवति। कारणम् उत्पत्ति कस्य भवति? यस्य अनित्यस्य भवति। शब्दः तु नित्यः, तर्हि तस्य उत्पत्तिः अस्य अनादिनिधनं ब्रह्म, अनादि अस्ति, अनादि अस्ति शब्दः, तेन तथा नास्ति। तर्हि अत्र आश्रयैः इत्युक्ते जातीनाम् आश्रयैः, जात्यै आश्रयः तु अपेक्षितः। गोत्वं गावं विना तु न भवति, घटत्वं घटपदार्थं विना तु न भवति। घटपदार्थः तस्य आश्रयः। आश्रयैः, जातीनाम् आश्रयैः घटादिभिः नित्यानां जातीनां व्यक्तिः इष्यते। व्यक्तिः इष्यते इत्युक्ते अभिव्यक्तिः इष्यते इत्यर्थः। व्यक्तिः इष्यते नाम अभिव्यक्तिः इष्यते। कस्य अभिव्यक्तिः इष्यते? जातीनाम् अभिव्यक्तिः इष्यते। केन द्वारा? आश्रयैः इत्युक्ते घटपटादि व्यक्तिभिः इत्यर्थः। आश्रयैः घटपटादि व्यक्तिभिः नित्यानां जातीनां व्यक्तिः इष्यते इत्युक्ते अभिव्यक्तिः इष्यते इत्यर्थः। अतः अनित्येषु घटादिषु नियमेन अभिव्यक्तिः अनन्तरं निश्चयेन भवति। तेन अतः अनित्येषु घटादिषु अभिव्यक्तिः इति नियमेन व्यवस्थिता च न। अर्थात् तत्र किं नास्ति इति वदति। अतः अनित्येषु इत्युक्ते अनित्येषु घटपटादिषु परम् अभिव्यक्तिः इति प्रकाशनमिति नियमेन व्यवस्थिता च न। अर्थात् कथं नास्ति? अभिव्यङ्गत्वं न अनित्यत्वम् इति नियमः नास्ति इत्यर्थः। अर्थात् अभिव्यङ्ग्यत्वम् अनित्यत्वम् इति नियमः नास्ति, इति व्यवस्था नास्ति। यत्र अभिव्यक्तिः भवति तत्सर्वं, यत्र यत्र अभिव्यक्तिः भवति तत्सर्वम् अनित्यमस्ति इति व्यवस्था च न। अर्थात् अनित्येषु एव अभिव्यक्तिः भवति इति। अतः अनित्येषु अभिव्यक्तिः इति नियमेन व्यवस्था च न, तदपि नास्ति। अर्थात् इत्युक्ते आशयः कः? अभिव्यङ्ग्यत्वं न अनित्यत्वम् अथवा इति तथा नियमः नास्ति। नित्यायाः जातेः अपि अभिव्यङ्गत्वस्य दर्शनेन अनित्यत्वमिति अनित्यत्वव्यभिचारी अभिव्यङ्ग्यत्वं न अनित्यत्वसाधनक्षममिति भावः। इदस्य किञ्चित् विवरणं दत्तम्। इत्युक्ते सामान्य आशयः कः? सामान्य आशयः एषः अस्ति, तत्र अभिव्यङ्ग्यत्वम् अनित्यत्वं न, तथा व्यवस्था नास्ति। यद्यत् अभिव्यङ्ग्यं भवति, अभिव्यक्तं भवति, तत्सर्वम् अनित्यमस्ति इति तथा नास्ति, इति तस्य आशयः। पुनरेकवारम् अन्वयं पश्यामः। नित्यानां जातीनाम् आश्रयैः इत्युक्ते घटपटादि व्यक्तिभिः व्यक्तिः इष्यते, अभिव्यक्तिः इष्यते। अतः इति कंसे
अतः अतः किं भवति? अतः अनित्येषु परम् अभिव्यक्तिः इति नियमेन व्यवस्थिता च न, अर्थात नियमेन तत्र कापि तथा व्यवस्थिता नास्ति इत्यर्थः। इति तस्य श्लोकस्य सामान्यतः तस्य विवरणम्। अर्थः अवगतः इति मन्ये। वयम् अग्रे गच्छामः, एकवारं पठामः, तदनन्तरं वयम् अग्रे गच्छामः। न चानित्येष्वभिव्यक्तिर् न चानित्येष्वभिव्यक्तिर् नियमेन व्यवस्थिता नियमेन व्यवस्थिता आश्रयैरपि नित्यानाम् आश्रयैरपि नित्यानां जातीनां व्यक्तिरिष्यते। जातीनां व्यक्तिरिष्यते। तत्र इदानीम् अग्रिमा कारिका षण्णवतितमा कारिका। तत्र इदानीं नित्यम् अनित्यम् इति विषयद्वयम्। नित्यम् अनित्यम् इति एकैकस्य वस्तुनः स्वभावः। नित्यम् अनित्यम् इति एकैकस्य वस्तुनः स्वभावः भवति। यदा वयं वदामः तत्र एवमस्ति, यथा कश्चन घटः अभिव्यक्तः भवति। अभिव्यक्तः घटः अनित्यम् इत्युच्यते, तद् अभिव्यक्तः जातः इति कारणेन नास्ति। तत्र पूर्वपक्षं वदामि अहं। तत्र एवमस्ति, तद् वस्तुतः इदानीं तदेव तस्मिन्नेव विषये उक्तमस्ति। अभिव्यक्ति इति यत्र अस्ति तत्र सर्वत्र अनित्यम् अस्ति इति तु नास्ति इति पूर्वतनकारिकया प्रतिपादितः। ततः अग्रे किञ्चित् आचार्यः अपराम् एकाम् आशङ्काम् अत्र उपस्थापयति। अपरा आशंका एषा अस्ति, शब्दः अनन्तरं ध्वनिः, एतयोः व्यङ्ग्यव्यञ्जकभावः अस्ति। शब्दः व्यङ्ग्यः, ध्वनिः व्यञ्जकः। शब्दः व्यङ्ग्यः, ध्वनिः व्यञ्जकः। कारण ध्वनिना शब्दः अभिव्यक्तः भवति। यदा तत्र एवमस्ति, व्यङ्ग्यव्यञ्जकयोः समानदेशः स्यात्। व्यङ्ग्यव्यञ्जकयोः समानदेशः भवति। मम गृहस्य अन्तः एकः दीपः प्रकाश्यते। तत्तु मम गृहस्य अन्तः यानि वस्तूनि सन्ति तस्य प्रकाशनं करोति। अपरस्य गृहस्य अन्तः यानि वस्तूनि सन्ति तस्य प्रकाशनं तु न करोति। किमर्थं? तत्र व्यङ्ग्यव्यञ्जकयोः समानदेशः। यत्र मम गृहे मम प्रकोष्ठे लैट् अस्ति चेत् तद् अत्र यानि वस्तूनि सन्ति तस्य प्रकाशनं भवति। तत्र अपरस्मिन् गृहे किम् अस्ति इति मम गृहस्य प्रकाशः तत्र न अभिव्यञ्जयति। तर्हि समानदेशत्वम् आवश्यकं व्यङ्ग्यव्यञ्जकयोः इति अस्ति। इदानीं ध्वनि अनन्तरं शब्दः इति विषयः। तत्र ध्वनेः स्फोटस्य च समानदेशः नास्ति। ध्वनि कण्ठताल्वादिस्थानेभ्यः निष्पद्यते। स्फोटः तु आन्तरिकः अस्ति। स्फोटस्य स्थानं कुत्र अस्ति? अन्तरि अस्ति, अन्तः।
ध्वनिः कुत्र अस्ति? कण्ठतालुवादिस्थाने भवति। तर्हि अत्र किं नास्ति? द्वयोः समानदेशत्वं नास्ति। समानदेशत्वं नास्ति चेत् ध्वनि स्फोटस्य व्यञ्जकेन भवितुं न शक्यते इति आशंका। ध्वनिः स्फोटस्य व्यञ्जकत्वेन भवितुं न शक्यते इति आशंका आचार्यः उपस्थापयति। कारणं किम्? कारणम् एतयोः द्वयोः, कयोः द्वयोः? ध्वनिस्फोटयोः समानदेशत्वं नास्ति। व्यञ्जकौ भवितुं समानदेशत्वम् आवश्यकम्। यथा दीपः, दीपस्य प्रकाशः, यत्र दीपः अस्ति तत्रत्य वस्तूनि प्रकाशयति, अपरत्र वस्तूनि न प्रकाशयति। तत्र कारणं समानदेशत्वम् आवश्यकम् इति। तर्हि यदि एवमस्ति चेत् इति आक्षेपः, अर्थात् आक्षेपः एवम्, आशंका अस्ति, आक्षेपः अस्ति। तस्य उत्तरं, तस्याः आशंकायाः समाधानम् आचार्यः अनया कारिकया क्रियते। कारिकां पठामः। देशादिभिश्च सम्बन्धो देशादिभिश्च सम्बन्धो दृष्टकायवतामिह दृष्टकायवतामिह देशभेदविकल्पेऽपि देशभेदविकल्पेऽपि न भेदो ध्वनिस्फोटयोः न भेदो ध्वनिशब्दयोः देशादिभिश्च सम्बन्धो दृष्टकायवतामिह दृष्टकायवतामिह देशभेदविकल्पेऽपि देशभेदविकल्पेऽपि न भेदो ध्वनिस्फोटयोः न भेदो ध्वनिस्फोटयोः। पश्यामः। देशादिभिः च सम्बन्धः दृष्टः कायवताम् इह देशभेदविकल्पेऽपि न भेदो ध्वनिस्फोटयोः इति। देशादिभिश्च सम्बन्धः, देशादिभिः च सम्बन्धः दृष्टः कायवताम् इह देशभेदविकल्पेऽपि न भेदः ध्वनिस्फोटयोः इति पदच्छेदः। इह, इह इत्युक्ते इह लोके, इह इत्युक्ते लोके, इह लोके कायवताम्, कायवताम् इत्युक्ते मूर्तशरीरिणाम् इत्यर्थः। अर्थात् मूर्तानां परिच्छिन्नपरिमाणवताम् इत्यर्थः। केनापि प्रकारेण परिमाणः भवति तादृशानाम् इति। तस्यैव मूर्तम् इत्युच्यते। मूर्तमिति यस्य परिमाणः भवति तस्य मूर्तम् इति संज्ञा भवति। केनापि प्रकारेण तस्य परिमाणः भवति। परिच्छिन्न परिमाणवतां घटादीनाम् इति मूर्तानां कायवताम् इति उच्यते। कायवताम् इत्युक्ते मूर्तानाम् इत्यर्थः।
कायवतां यस्य मूर्तत्वमस्ति तेषां परं देशादिभिः सम्बन्धः दृष्टः। तस्य कश्चन विशेषदेशेन सह सम्बन्धः भवति। यदा घटः भवति, पटः भवति, तस्य देशसम्बन्धः भवति। कुत्रचित् अस्ति इति देशसम्बन्धः भवति। लोकस्वभावः तदेव उक्तं। तत्र किमस्ति, यदा इह लोके कायवताम् इत्युक्ते मूर्तानां किमस्ति, देशादिभिः सम्बन्धः दृश्यते, सम्बन्धः दृष्टः। विशिष्य एकैकदेशेन सह अयमेतद्देशस्थः अयमेतद्देशस्थः इत्येवं रूपः दृष्टः, सम्बन्धः दृष्टः। कीदृशः सम्बन्धः? अयमेतद्देशस्थः, एषः घटः अत्र अस्ति, देशसम्बन्धः। अयमेतद्देशस्थः इत्येवं रूपः दृष्टः। न अमूर्तस्य, अमूर्तस्य तथा नास्ति। यस्य मूर्तत्वं नास्ति तस्य तेषां किं नास्ति, तेषां तु तथा नास्ति देशसम्बन्धः। ध्वनिशब्दयोः विषये, तत्र ध्वनिशब्दयोः विषये, ध्वनिशब्दयोः इति अस्ति कारिकायां। ध्वनिशब्दयोः विषये अर्थात् ध्वनि अनन्तरं स्फोटः, शब्दः, एतयोः द्वयोः विषये तथा नास्ति। किमर्थं? ध्वनेः अपि कायवत्वं नास्ति, मूर्तत्वं नास्ति, शब्दस्यापि मूर्तत्वं नास्ति। शब्दः मूर्तः नास्ति, शब्दः कायवत् नास्ति, ध्वनिः अपि तथा अस्ति। ध्वनेः कुत्र मूर्तत्वम् अस्ति? यदा घटः पटः इव ध्वनिः इति वयं दर्शयितुं शक्नुमः वा? न। इत्युक्ते तस्यापि किं नास्ति, मूर्तत्वं नास्ति। मूर्तत्वं यस्य अस्ति तस्य देशसम्बन्धः भवति। समानदेशः, दूरदेशः इत्यादि प्रयोगः मूर्तवस्तूनां भवति। मम गृहं भवतः गृहं दूरे अस्ति। कथं भवति दूरः? कथं भवति दूरमिति? तद् मूर्तमस्ति। तेन कारणेन अत्र तथा नास्ति। ध्वनिः अमूर्तमस्ति, शब्दः स्फोटः अमूर्तमस्ति। तेन कारणेन एतयोः मध्ये देशभेदविकल्पेऽपि अर्थात् दृश्यते एव, विकल्पः अस्ति, दृश्यते। अरे ध्वनिः तु कण्ठतालुआदिस्थाने अस्ति, शब्दः तु अन्तरि हृदिस्था मध्यमाज्ञेया हृदयदेशे अस्ति। तर्हि शब्दस्य देशः हृदयाकाशः, हृदयदेशः, ध्वनेः देशः कण्ठतालुआदि इति विकल्पः दृश्यते। अर्थात् भिन्न भिन्न स्थानमिति तत्र विकल्पः दृश्यते, परन्तु तथा नास्ति। तदेव तत्र आचार्यः वदति, ध्वनिशब्दयोः विषये, विषये इति तत्र नास्ति, विषये इति अस्माभिः योजनीयम्। तत्र ध्वनिशब्दयोः विषये किमस्ति, देशभेदविकल्पेऽपि, देशभेदविकल्पेऽपि अर्थात् कुत्रचित् देशभेदविकल्पः इव दृश्यते, तथा नास्ति। तथापि किमस्ति, देशभेददेशयोः श्रोत्र हृदयाकाशरूपयोः औपाधिकभेदवत्वेऽपि एक औपाधिकभेदमस्ति, उपाधिभेदः अस्ति तत्र। वस्तुतः आकाशस्य एकत्वेन न देशभेदः, शब्दगुणकम् आकाशम्, शब्दगुणकम् आकाशम्, आकाशः समानः। तेन कारणेन तत्र किं नास्ति, देशभेदः नास्ति। तदेव आचार्यः कथयति, ध्वनि शब्दयोः विषये देशभेदविकल्पेऽपि
किं नास्ति न वास्तविकः भेदः न भेदः इति उक्तं न भेदः इत्युक्ते न वास्तविकः भेदः परं तत्र किमस्ति तत्र केवलं दृश्यते औपाधिकभेदः आश्रियते परन्तु वास्तविकः भेदः मूलतः तत्र भेदः नास्ति इत्यर्थः तस्मात् कः आशयः पूर्वमुक्तं व्यङ्ग्यव्यञ्जकभावः नास्ति ध्वनिस्फोटयोः इति भवन्तः वक्तुं न शक्नुवन्ति किमर्थं भवन्तः उक्तवन्तः समानदेशः इति विषयः समानदेशत्वं नास्ति समानदेशत्वम् अत्र नास्ति इति कृत्वा व्यङ्ग्यव्यञ्जकयोः किं नास्ति इति क्षम्यतां ध्वनिस्फोटयोः व्यङ्ग्यव्यञ्जकभावः नास्ति इति भवन्तः वक्तुं न शक्नुवन्ति किमर्थम् इत्युक्ते देशसम्बन्धः मूर्तानां वस्तूनां कायवतामेव भवति अमूर्तानां वस्तूनां देशसम्बन्धः न भवति ध्वनिः अमूर्तः स्फोटः अपि अमूर्तः तेन कारणेन अत्र समानदेशः इति वस्तुतः नास्ति इति वक्तुं न शक्यते तत्र तु औपाधिकभेदः दृश्यते परन्तु समानदेशत्वं तु अस्ति एव इति तत्र उक्तम् शब्दः मूर्तः नास्ति सः नित्यः अस्ति अनन्तरं शब्दः सर्वव्यापी अपि अस्ति तत्र एवमस्ति व्यञ्जकस्य ध्वनेः यः देशः तादृशसमदेशः स्फोटस्य नास्ति इति वक्तुं न शक्यते व्यङ्ग्यः शब्दः हृदयाकाशे अस्ति अनन्तरम् उभयमपि तत्र एक एव देशः महाभाष्ये एकं वाक्यम् अस्ति महाभाष्ये उच्यते श्रोत्रोपलब्धिः बुद्धिनिर्ग्राह्यः प्रयोगेण अभिज्वलितः आकाशदेशः शब्दः इति शब्दस्य विवरणं करोति आचार्यः श्रोत्रोपलब्धिः बुद्धिनिर्ग्राह्यः प्रयोगेण अभिज्वलितः आकाशदेशः शब्दः इति एकं च पुनराकाशम् आकाशः एकः आकाशः तु एकः एव अस्ति आकाशदेशः शब्दः शब्दस्य देशः कः आकाशः अनन्तरं सः शब्दः कथम् अभिज्वलितः अस्ति श्रोत्रोपलब्धि बुद्धिनिर्ग्राह्यः प्रयोगेण अभिज्वलितः शब्दः तर्हि तस्य देशः आकाशः तर्हि आकाशे एव सर्वम् आकाशदेशः भवति अस्य एकं च पुनराकाशः आकाशः कति आकाशाः सन्ति आकाशः तु एकः एव तर्हि समानदेशः एव अस्ति एकस्मिन्नेव देशे शब्दः ध्वनिः च भवति इति श्रोत्रेन्द्रियप्राप्ति बुद्धिनिर्ग्राह्यः योग्यप्रयोगेण सुव्यक्तः भवति आकाशदेशे वर्तमानः शब्दः सः एक एव अस्ति इति तस्य आशयः तर्हि तत्र व्यङ्ग्यव्यञ्जकयोः ध्वनिस्फोटयोः व्यङ्ग्यव्यञ्जकभावः नास्ति इति वक्तुं भवन्तः समानदेशमिति विषयं स्वीकृत्य न शक्यते तत्र समानदेशत्वम् अस्ति आकाशदेशः इत्यर्थः तावदेव एतस्मिन् विषये एकवारम् अन्वयं पश्यामः इह लोके कायवतां परं देशादिभिः सम्बन्धः दृष्टः ध्वनिशब्दयोः विषये देशभेदविकल्पे अपि न वास्तविकः भेदः इति तावदस्ति पठामः एकवारम्
देशादिभिश्च सम्बन्धो देशादिभिश्च देशादिभिश्च सम्बन्धो सम्बन्धो दृष्टः कायवतामिह। दृष्टः दृष्टः कायवतामिह। कायवतामिह। देशभेदविकल्पेऽपि देशभेदविकल्पेऽपि न भेदो ध्वनिशब्दयोः। देशभेदविकल्पेन न भेदो भेदो ध्वनिशब्दयोः। ध्वनियोः।